पृथिव्याम्बय ओघजे गुपयो दिव्यान्धर्के पयोधाः पयज्वदेः प्रदिशः सन्तु भय्याम्बा विष्णोरराटमति विष्णोः सप्तेष्ठो विष्णोः स्योरसि विष्णो वैष्णवमति विष्णुवेत्मा अग्निर्देवता पातो देवता सूर्यो देवता देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो वरुणो देवता। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवश्ववां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः ज्येष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः घोरेभ्योऽथ घोरेभ्यो घोरघोरनरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां मा शिवो नाम जस्वादिस्ते पिता नमस्ते अस्तु मामाहि गोंसेः न्यायुगेनाद्याय प्रजननाय रायभोगाय सुप्रजास्त्वाय सुवेद्याय विश्वानि देव सवितुर्दुरितानि परासुवायतपदरात् कन्नासुवाद्योः शान्ति तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः ब्रह्मशान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः रामा शान्तिः देवो सर्वेषां मायिकवेदानागुणतो यस्सामतमेकामयि भयनिर्वेदानागो विकिञ्चते शान्ते तुष्टिश्च सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जैन्यां महाकालाम् ओंकारं ममलेश्वरः परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करम् वाराणस्यां तु विश्वेशां त्र्यम्बकं गौतमी तटे एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः ॐ कालहरः कष्टहरः दुःखहरः दारिद्र्यहरः सर्वपापहरः हर हर महादेव शंभो बोलिए उमापति महादेव की जय।